संस्कृत भाषा शिक्षण में आपका हार्दिक स्वागत है। पूर्व भाग में हमने तृतीया विभक्ति रूपों के बारे में जानकारी प्राप्त की। इस भाग में उसके बारे में और भी जानकारी प्राप्त करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां स्वागतम्। वयं तृतीया विभक्तेः अभ्यासं कृतवन्तः। इदानीं कानिचन वाक्यानि वदामः। अहं वाक्यं वदामि, भवन्तः तत्र तृतीया विभक्तिं योजयन्तु। रामः सुधाखण्डः लिखति। रामः सुधाखण्डेन लिखति। एवं तत्र तृतीया विभक्तिं योजयन्तु। सः बाणः ताडयति। बाणेन ताडयति। वर्णकारः कूर्चः लिखति। वर्णकारः कूर्चेन लिखति। सुरेशः कुञ्चिका उद्घाटयति। सुरेशः कुञ्चिकया उद्घाटयति। न सः कुञ्चिकया उद्घाटयति। वदन्तु। सः कुञ्चिकया उद्घाटयति। माता कलशः आनयति। माता कलशः आनयति। जनाः वाहनं गच्छन्ति। जनाः वाहनेन गच्छन्ति। एषः अङ्कनी लिखति। एषः अङ्कन्या लिखति। भवन्तः चमसेन किं किं कुर्वन्ति? भवती वदतु। अहं चमसेन अन्नं खादामि। उत्तमम्। अहं चमसेन शर्करां खादामि। अहं चमसेन मधुरं खादामि। अहं चमसेन औषधं पिबामि। छुरिकया किं किं कुर्वन्ति? अहं छुरिकया फलं कर्तयामि। अहं छुरिकया मालां कर्तयामि। अहं छुरिकया शाखं कर्तयामि। अहं छुरिकया खादनं कर्तयामि। अहं छुरिकया सस्यं कर्तयामि। छुरिकया। अहं छुरिकया सस्यं कर्तयामि। गुडेन किं किं कुर्वन्ति? गुडेन पायसं कुर्वन्ति। अहं गुडेन मिष्टान्नं करोमि। पुनः वदतु। अहं गुडेन मिष्टान्नं करोमि। गुडेन औषधं कुर्वन्ति। भवान् कथं विद्यालयं गच्छति? अहं द्विचक्रिकया विद्यालयं गच्छामि। भवान् कथं गच्छति? अहं त्रिचक्रिकया विद्यालयं गच्छामि। अहं नौकया गच्छामि। अहं विमानया गच्छामि। पुनः वदतु। अहं विमानया शालां गच्छामि। विमानेन शालां गच्छामि। अहं कर्णाभ्यां शृणोमि। अहं नेत्राभ्यां पश्यामि। अहं पादाभ्यां चलामि। अहं हस्ताभ्यां कार्यं करोमि। भवान् कर्णाभ्यां किं करोति? अहं कर्णाभ्यां सङ्गीतं शृणोमि। भवान् किं करोति? अहं कर्णाभ्यां वेदं शृणोमि। भवान् किं करोति? अहं कर्णाभ्यां वेदघोषं शृणोमि। भवान् नेत्राभ्यां किं पश्यति? अहं नेत्राभ्यां फलं पश्यामि। अहं नेत्राभ्यां वृक्षं पश्यामि। अहं नेत्राभ्यां चित्रं पश्यामि। उत्तमम्। अहं हस्ताभ्यां कार्यं करोमि। अहम् अन्तः आगच्छामि वा? किमर्थं विलम्बेन आगतवान्? पादाभ्याम् आगतवान्, अतः विलम्बः जातः। अस्तु, उपविशतु। अहं सन्तोषेण पाठं पठामि। भवन्तः सन्तोषेण पाठं पठन्ति वा? अहम् आनन्देन सम्भाषणं करोमि। भवन्तः आनन्देन सम्भाषणं कुर्वन्ति वा?
अस्तु वयम् आनन्देन सम्भाषणं कुर्मः। पिता प्रीत्या पुत्रीं पालयति, माता सहनया पुत्रं पोषयति, भक्तः भक्त्या देवं नमति, कृषकः कष्टेन कार्यं करोति। एवं सन्तोषः सन्तोषेण, आनन्दः आनन्देन, कष्टं कष्टेन, सुखं सुखेन, प्रीतिः प्रीत्या, दया दया, दयया दया दयया, करुणा करुणा, सन्तोषः सन्तोषेण। इदानीम् एतेषां शब्दानाम् उपयोगं कृत्वा वाक्यं रचयन्तु। भवती वदतु। अहं सन्तोषेण गृहं गच्छामि। सन्तोषेण अहं सन्तोषेण गृहं गच्छामि। अहम् आनन्देन निद्रां करोमि। अहं भयेन वनं गच्छामि। अहम् उत्साहेन गीतं गायामि। अहं क्लेशेन गणितं करोमि। अहं कष्टेन पाठं पठामि। अहं दुःखेन वैद्यालयं गच्छामि। अहं सन्तोषेण क्रीडामि। सन्तोषेण क्रीडामि। अहं सन्तोषेण क्रीडामि। अहं भक्त्या प्रार्थयामि। उत्तमम्। अहम् उत्साहेन भोजनं करोमि। अहं श्रद्धया सङ्गीताभ्यासं करोमि। अहं सुखेन दूरदर्शनं पश्यामि। अहम् उत्साहेन कलहं करोमि। कलहं करोति। अहं भक्त्या देवं नमामि। हर्ष, संतोष, दुख, दैन्य, लज्जा, श्रद्धा, भक्ति आदि शब्दों का तृतीया विभक्ति में हर्षेण, संतोषेण, दुखेन, दैन्येन, लज्जया, श्रद्धया, भक्त्या ऐसे रूप होंगे। मंजुनाथ उत्तिष्ठतु, गच्छतु। अनंत उत्तिष्ठतु। भवान् मंजुनाथेन सह गच्छतु। अनन्तः केन सह गतवान्? आगच्छतु। अनन्त मंजुनाथेन सह आगतवान्। अनन्तः केन सह आगतवान्? नित्यानन्दः जीवोत्तमेन सह संभाषणं करोति। नित्यानन्दः केन सह संभाषणं करोति? भवान् केन सह संभाषणं करोति? अहं श्रीकान्तेन सह सम्भाषणं करोमि। भवान् केन सह आगतवान्? अहं मञ्जुनाथेन सह आगतवान्। उत्तमम्। अश्विनी शिल्पया सह संभाषणं करोति। उत्तिष्ठतु। आप्ता अंशया सह नृत्याभ्यासं करोति। उत्तिष्ठतु। अहल्या दीपिकया सह चित्रमन्दिरं गच्छति। उत्तिष्ठतु। मिथिला अश्विन्या सह क्रीडति। उत्तिष्ठतु। उत्तिष्ठतु। अंशा दीप्त्या सह नगरं गच्छति। मंजुनाथः मंजुनाथेन सह, गोविन्दः गोविन्देन सह, अनन्तः अनन्तेन सह, सागरः सागरेण सह, आकाशः आकाशेन सह, अंकितः अंकितेन सह, नित्यानन्दः नित्यानन्देन सह, रमेशः रमेशेन सह, दिनेशः दिनेशेन सह, बालकः बालकेन सह, शिल्पा शिल्पया सह, मिथिला मिथिलया सह, मधुरा मधुरया सह, माला मालया सह, शान्तला शान्तलया सह, रमा रमया सह, मिथिला मिथिलया सह, आप्ता आप्त्या सह, नंदिनी नन्दिन्या सह, अश्विनी अश्विन्या सह, भास्करी
भास्कर्या सह पार्वती पार्वत्या सह इदानीं वयम् एकम् अभ्यासं कुर्मः। फलके शब्दत्रयं लिखितमस्ति। एतेषां शब्दानाम् उपयोगं कृत्वा वाक्यं रचयामः। यथा लक्ष्मणः रामः वनं। लक्ष्मणः रामेण सह वनं गतवान्। तथा एव रविः मित्रं नगरम्। मित्रेण सह नगरं गतवान्। गोपालः शिवः सम्भाषणम्। गोपालः शिवेन सह सम्भाषणं कृतवान्। गोविन्दः सखी चर्चा। गोविन्दः सख्या सह चर्चां कृतवान्। माता पुत्री बन्धुगृहम्। माता पुत्र्या सह बन्धुगृहं गतवती। गतवती माता पुत्र्या सह बन्धुगृहं गतवती। वदन्तु। माता पुत्र्या सह बन्धुगृहं गतवती। सः रमेशः कलहः। सः रमेशेन सह कलहं कृतवान्। लता सुमा कार्यम्। लता सुमया सह कार्यं कृतवती। केशवः सुरेशः भोजनम्। केशवः सुरेशेन सह भोजनं कृतवान्। रोगी वैद्यः चिकित्सालयः। रोगी वैद्येन सह चिकित्सालयं गतवान्। मालिनी शारदा शाला। मालिनी शारदया सह शालां गतवती। हेमा पार्वती पाठः। हेमा पार्वत्या सह पाठं पठितवती। हेमा पार्वत्या सह पाठं पठितवती। हेमा पार्वत्या सह पाठं पठितवती। उत्तमम्। अहम् इदानीं शब्दान् वदामि। भवन्तः सः इति उपयुज्य वाक्यानि रचयन्तु। गोविन्दः माधवः अभ्यासं करोति। गोविन्दः माधवेन सह अभ्यासं करोति। उत्तमम्। अहं मित्रं सम्भाषणं करोमि। अहं मित्रेण सह सम्भाषणं करोमि। केशवः अरुणः कलहं करोति। केशवः अरुणेन सह कलहं करोति। शेखरः सुदर्शनः क्रीडति। शेखरः सुदर्शनेन सह क्रीडति। उत्तमम्। सौरभा सुमना विहारं करोति। सौरभ सुमनेन सह विहारं करोति। सौरभा सुमनया सह विहारं करोति। सौरभ सुमनया सह विहारं करोति। मधुरा शोभा पाठं पठति। मधुरा शोभया सह पाठं पठति। गीता सीमा श्लोकं वदति। गीता सीमया सह श्लोकं वदति। निरुपमा पूर्णिमा पाकं करोति। निरुपमा पूर्णिमया सह पाकं करोति। राधिका सरोजा गीतं गायति। राधिका सरोजया सह गीतं गायति। माला अनुजा आपणं गच्छति। माला अनुजया सह आपणं गच्छति। सह यह एक अव्यय है जिसका अर्थ है साथ। जब हम इसका प्रयोग करते हैं तो जिसके साथ इसका प्रयोग करते हैं उस शब्द की तृतीया विभक्ति होती है। तैलेन विना दीपः न ज्वलति। तैलेन विना दीपः न ज्वलति। आहारेण विना जीवनं कष्टम्। जलेन विना मीनाः न जीवन्ति। इदानीं विना इति शब्दप्रयोगं कृत्वा एकैकं वाक्यं वदन्ति वा? भवती वदतु। जलेन विना जीवनम् अशक्यम्। जलेन विना जीवनं कष्टम्।
मित्रेण विना अहं जीवितुं न इच्छामि। धनेन विना जीवनं कष्टम्। सङ्गीतेन विना अहं न जीवामि। अहम् उपनेत्रेण विना न पश्यामि। उत्तम। बिना के अर्थ में ही विना शब्द का प्रयोग होता है और विना शब्द के पहले तृतीया विभक्ति का प्रयोग होता है। यदा अंधकारः भवति तदा दीपं ज्वालयामः। यदा तदा। यदा अंधकारः भवति तदा दीपं ज्वालयामः। यदा बुभुक्षा भवति तदा भोजनं कुर्मः। यदा अनारोग्यं भवति तदा चिकित्सालयं गच्छामः। यदा परीक्षा अस्ति तदा पठन्ति। यदा विरामः भवति तदा प्रवासं गच्छन्ति। यदा तदा। अहं वाक्यद्वयं वदामि, भवन्तः यदा तदा योजयित्वा वदन्तु। विद्युत् गच्छति, सिक्थवर्तिकां ज्वालयन्ति। यदा विद्युत् गच्छति तदा सिक्थवर्तिकां ज्वालयन्ति। सूर्योदयः भवति, कमलं विकसति। यदा सूर्योदयः भवति तदा कमलं विकसति। पिपासा भवति, जलं पिबतु। यदा पिपासा भवति तदा जलं पिबतु। पूजा भवति, घण्टानादं कुर्वन्ति। यदा पूजा भवति तदा घण्टानादं कुर्वन्ति। वृष्टिः भवति, बीजं वपन्ति। यदा वृष्टिः भवति तदा बीजं वपन्ति। यदा वृष्टिः भवति तदा बीजं वपन्ति। यदा वृष्टिः भवति तदा बीजं वपन्ति। सखी मिलति, सम्भाषणं करोमि। यदा सखी मिलति तदा सम्भाषणं करोमि। परीक्षा समाप्यते, सन्तोषः भवति। यदा परीक्षा समाप्यते तदा सन्तोषः भवति। इदानीं यदा तदा उपयुज्य वाक्यानि रचयन्तु। भवती वदतु। यदा वृष्टिः भवति तदा सस्यानि वर्धन्ते। यदा रात्रिः भवति तदा अहं निद्रां करोमि। उत्तमम्। यदा इच्छा भवति तदा अहं खादामि। यदा कार्यक्रमः भवति तदा नाट्यं करोमि। समीचीनम्। यदा संस्कृतं शृणोमि तदा आनन्दः भवति। बहु उत्तमम्। यदा मम सखी पाठं पठति तदा अहमपि पठामि। यदा सायङ्कालः भवति तदा अहं पूजां करोमि। यदा दुःखं भवति तदा अहं निद्रां करोमि। यदा खेदः भवति तदा नृत्यं करोमि। यदा सूर्योदयः भवति तदा अहम् उत्तिष्ठामि। यदा शनिवासरः भवति तदा अहं देवालयं गच्छामि। यदा धनं न भवति तदा जीवनं कष्टम्। यदा मनुष्यं कष्टम् आप्नोति तदा सः दैवं स्मरति। यदा मनुष्यस्य कष्टं भवति तदा सः दैवं स्मरति। यदा कार्यक्रमः भवति तदा अहं गायामि। यदा सूर्यास्तं भवति तदा दीपं ज्वालयन्ति। यदा सूर्यास्तः भवति तदा दीपं ज्वालयन्ति। यदा सूर्यास्तः भवति तदा दीपं ज्वालयन्ति। यदा दुःखः भवति तदा रोदनं करोमि। यदा दुःखं भवति तदा रोदनं करोमि। यदा दुःखं भवति तदा रोदनं करोमि। यदा सायङ्काले भवति तदा यदा सायङ्कालः भवति तदा क्रीडामि। यदा सायङ्कालः भवति तदा अहं क्रीडामि। जब तब इस अर्थ में यदा तदा इन शब्दों का प्रयोग किया जाता है। भगवत गीता के इस प्रसिद्ध श्लोक में इन्हीं शब्दों का प्रयोग किया गया है।
यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदा आत्मानं सृजाम्यहम्। इदानीम् एकं सुभाषितं शृणुमः। अपार भूमि विस्तारम् अगण्य जनसंकुलम् राष्ट्रं संघटनाहीनम् प्रभवेन्नात्मरक्षणे अपार भूमि विस्तारम् अगण्य जनसंकुलम् राष्ट्रं संघटनाहीनम् प्रभवेन्नात्मरक्षणे। इदानीं श्रुतस्य सुभाषितस्य अर्थः एवम् अस्ति। एतस्मिन् सुभाषिते संघटनस्य महत्त्वम् उक्तमस्ति। यद्यपि कस्मिंश्चित् राष्ट्रे विशाला भूमिः अस्ति, अपारा जनसंख्या अस्ति, तथापि तस्मिन् राष्ट्रे यदि संघटनं न भवति तर्हि तद् राष्ट्रम् आत्मरक्षणे समर्थं न भवति। एवं संघटनस्य महत्वम् एतादृशम् अस्ति। इस सुभाषित में संगठन का महत्व बताया गया है। बहुत बड़ी जमीन होते हुए भी और बहुत ज्यादा आबादी होते हुए भी राष्ट्र यदि संगठित नहीं हो तो वह अपनी रक्षा नहीं कर सकता। अहम् इदानीम् एकां कथां वदामि। सर्वे सावधानेन शृण्वन्तु। रामपुरे सुब्रह्मण्यशास्त्री इति कश्चन गृहस्थः आसीत्। तस्य पत्नी शान्ता। तौ द्वौ अपि सर्वदा गृहे कलहं कुरुतः स्म। एतेन पार्श्वगृहस्थाः सर्वे बहु कष्टम् अनुभवन्ति स्म। एकदा तं ग्रामं कश्चन योगीश्वरः आगतवान्। सः सिद्धिं प्राप्तवान् इति वार्ता सर्वत्र प्रसृता। तदा शान्ता तत्र गत्वा योगीश्वरं दृष्टवती। सा वदति, भोः महात्मन्, अस्माकं गृहे सर्वदा कोलाहलः भवति। एतेन अहं बहु कष्टम् अनुभवामि। पार्श्वे सर्वे जनाः माम् उपहसन्ति। अतः एतस्य निवारणं कृपया वदतु इति। तदा योगीश्वरः नेत्रे निमील्य किञ्चित् कालम् उपविष्टवान्। अनन्तरम् उक्तवान्, भद्रे, चिन्तां न करोतु, एतस्य परिहारम् अहं वदामि। अहं भवत्यै दिव्यं जलं ददामि। भवती गृहं गत्वा एतद् जलं पत्युः आगमनात् पूर्वं मुखे स्थापयित्वा उपविशतु। अनन्तरं योगीश्वरः जलं दत्तवान्। शान्ता गृहं गतवती। पत्युः आगमनात् पूर्वं जलं मुखे स्थापयित्वा उपविष्टवती। सायङ्काले सुब्रह्मण्यः सर्वाणि कार्याणि समाप्य गृहम् आगतवान्। यदा गृहम् आगतवान् तदा शान्ता तस्मै पानीयं दत्तवती। पानीयं पीत्वा सः कोपेन उक्तवान्, एतत् किं पानीयं वा? एतत् पातुमेव न शक्यते। अनन्तरं सः बहिः गतवान्, उपविष्टवान्। यद्यपि शान्तायाः कोपः आगतः तथापि सा मौनम् उपविष्टवती, यतः तस्याः मुखे योगीश्वरेण दत्तं दिव्यं जलम् आसीत्। एवमेव कानिचन दिनानि अतीतानि। तेषां गृहे कोलाहलः एव न श्रूयते स्म। एतेन पार्श्वगृहस्थाः सर्वे सन्तोषम् अनुभवन्ति स्म। एकमासानन्तरं योगीश्वरेण दत्तं जलं समाप्तम्। अनन्तरं शान्ता योगीश्वरस्य समीपं गतवती, उक्तवती,
भोः स्वामिन्, जलं सर्वं समाप्तमस्ति, अतः पुनः दिव्यं जलं ददातु इति। तदा योगीश्वरः मन्दहासपूर्वकम् उक्तवान्, भद्रे, मया दत्तं जलं सामान्यजलमेव। भवती यदा जलं पूरयित्वा उपविशति स्म तदा किमपि वक्तुं न शक्नोति स्म। एतेन भवत्याः पतिः अपि किमपि वक्तुं न शक्नोति स्म। यथा एकेन हस्तेन करताडनं न भवति तथा एकेन अपि कलहं कर्तुं न शक्यते। तथा एव अहं श्रेष्ठः, अहं श्रेयान् इत्यपि स्पर्धा अपि न भवति। एतेन गृहे शान्तिः भवति। योगीश्वरस्य एतद् वचनं श्रुत्वा सन्तुष्टा शान्ता गृहं प्रत्यागतवती। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः।